नमः ओम इंद्रादिभ्य देवता मूर्तये नमः बलिं दत्वा ओम अग्नये नमः बलिं दत्वा ओम यमाय नमः बलिं दत्वा ओम तिरहृदये नमः बलिं ददामि ओम वरुणाय नमः बलिं ददामि ओम महापादवे नमः बलिं ददामि ओम ईशानाय नमः बलिं ददामि बलिं अर्घ्यं दत्वा ब्रह्मणे विष्णवे नमः बलिं ददामि बलिं अर्घ्यं दत्वा इंद्राय नमः अग्नये नमः यमाय नमः निरृतये नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः ब्रह्मणे विष्णवे नमः बलिं ददामि बलिं अर्घ्यं ददामि भरसप्तेषु सकलविध रूपदिव्य निवेद्यादिभिः सन्तोष्ये आग्रानार्थं घनाढकरोऽयं भूपः ओम घोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते हस्तरुद्ररूपेभ्यः